सावरं जंगमं जयत् पूरामो निर्मलव्योमाहङ्कारिप्रतिभुवान् ब्रह्मा विष्णु शिवो रुद्र ईश शक्ति सदाशिवः यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्या वशवङ्ककाः समुद्रा सरितशैल्या भूतं भव्यं भवोद्भवः साम्यवादजलं योग पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं पैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपदं कालमुखं भैरवशासनं शास्त्रं वैनायकं सौरं जैनमार्गदसंहिता सरसव्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षसुखं भोगो योग सत्यमनुर्महान् स्वस्ति ओं फट् स्वाहा।